कृष्णाम्बरधरं देवं विभुजं साधु संस्थितं सर्वपीडाहरं गुणां ध्यायेन्द्रहानोत्तमं गणेश्वरः शिरोरक्षेन् मुखं भक्तानिनाशनं करुणो कुशलं विरहातु नेत्र सर्वभयङ्करः कृष्णाङ्गो नासिकां रेक्षेत् कनिष्ठं मे शिखिकण्टका भुजो मे पातु सुभुजः शतनो नीलोत्पलप्रभं पातु मे हृदयं कौष्णो कुंसिं सुसकारधरस्तता कटिं मे विकटं पातु ऊरुं मे घोररूपवान् जानुनी पातु दीर्घङ्गो जङ्गो मे मङ्गलप्रदा गुलपा गुणरः पातु पादो मे पातु पादकः सर्वण्यपि ममङ्गानि पातु हासकरनन्दना यदिदं कवचं दिव्य सर्वपीडाहरं पठन्ति संज्ञायुक्तं सर्वान् कामान्